जय श्री राम। जय हनुमान। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं
तनुजवनाकृशानु ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनाकृशानु ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनाकृशानु ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनाकृशानु ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनाकृशानु ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनाकृशानु ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनाकृशानु ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनाकृशानु ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनाकृशानु ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनाकृशानु ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनाकृशानु ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं
वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि
अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं
ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं
रघुपति प्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपति प्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपति प्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपति प्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपति प्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपति प्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपति प्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपति प्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपति प्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपति प्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपति प्रियभक्तं वातजातं नमामि। अतुलितबलधामं
हेमशैलाभदेहं तनुजवनाकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं तनुजवनाकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं तनुजवनाकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं तनुजवनाकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं तनुजवनाकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं तनुजवनाकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं तनुजवनाकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं तनुजवनाकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं तनुजवनाकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं तनुजवनाकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं तनुजवनाकृशानुं ज्ञानिनं ग्रगण्यं
सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं
वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि अतुलितबलधामं हेमशैलाभदेहं
दनुजवनकृशानो ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानो ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानो ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानो ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानो ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानो ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानो ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानो ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानो ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानो ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानो ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं
वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं तनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। अतुलितबलधामं हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनं ग्रगण्यं सकलगुणोनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि।